न कर्मणा न प्रजया धनेन ध्यायेनैकेन मृतत्वमानसः परेण नागम्येदं गुहाय विभ्राजते यद्यतयो विशन्ते वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतयो शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतविमुच्यन्ते सर्वे ग्रहणं विपापं परमेश्वभूतं यत्पुण्डरीकं पुराद्यतगस्तं तदाभिहरे गगनं विशोकस्तस्मिन्यनं तदुपासितव्यं यो वेदान्तोऽक्षरप्रोक्तो वेदान्ते प्रतिष्ठितः तस्य प्रकृतिर्यस्याय परस्य महेश्वरः गुरुदेवो महादेवो गुरुदेवो सदाशिवः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। एवं गुण विशेषण विशिष्टानमस्य शुभतिथे शुभवारे शुभ नक्षत्रे अस्मिन् शुभ पुण्य काले ज्योतिर्भीमेश्वर महास्वामी प्रयुक्तान् मणे जलदक्लेश्वर महास्वामिनः एकवार रुद्राभिषेक पूज्यं कृत्वा अस्य यजमान नामधेयस्य अस्य श्री केम्पी मुनिस्वामी अय्या नामधेयस्य अस्य धर्मपत्नी नाम्याः मंगयक्का नामधेयस्य अस्य सपुत्राः सतीश नामधेयस्य कार्तिकेय नामधेयस्य अरुण नामधेयस्य सिंधु नाम्याः अंजना नाम्याः तनुष नामधेयस्य धीरन नाम्याः अस्या शिष्यवर्गस्य अस्या श्री एसपी शुभपुण्य काले ज्योतिर्भीमेश्वर महास्वामिनः श्रुति नाम्याः सुमति नामधेयस्य अभिनेश नाम्याः नित्या नाम्याः शरवणन नाम्याः प्रियंका नामधेयस्य विदु नामधेयस्य दीपक नाम्याः अस्या शुभतिथे शुभवारे शुभनक्षत्रे क्षेमस्थैर्य विजय आयुरारोग्यैश्वर्य धर्मार्थ काम्य मोक्ष चतुर्विध पुरुषार्थ पूर्वकेन अस्या श्री सन्निधौ सकल सौभाग्य प्राप्तिरस्तु पूर्वकेन ओम शंभवे नमः ओम शिवाय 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 नमः भूमिं विश्वतो मृत्वा हत्यतिष्ठदशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यं उदामृतत्वशेषानः यदन्नेनातिरोयते एतावानस्य महिमः आतो जागश्च पुरुषः पाद्यो विश्वभूतानि ॐ भद्रं कर्णेषु नामदेवाः भद्रं पक्षेमाशुचिरत्राः स्थिररङ्गैः स्वस्तुवागं सस्तनोभिः यशेव देवैतं यदायुः यो वैकां ब्रह्मणो वेदामृतेन हृतामुरे तस्मै ब्रह्मस्वरूपाय आयुष्यें प्रथमतो दीर्घमायुः
ಬರ್ರಿ ನೀವು ಓಂ ಶತಮಾನ ಭವತಿ ಶತ ಪುರುಷೇಂದ್ರಿಯಂ ಆಯುಷ್ಯೇಂದ್ರಿಯಂ ಪ್ರತಿಷ್ಠಿತಂ ದೀರ್ಘಮಾಯು ಅಣ್ಣ ಯೋಗ